18வது दशकं भृतुचरित्रं मोक्षाब्धिरागम्। जातस्य ध्रुवकुल एव तुङ्गतीर्थे अङ्गस्य व्यजनी सुतस्येवेन नाम यद्दोषव्यतितमति स राज्यवर्यः त्वत्पाद विहितमना वनं गतोऽभूत् पापोऽपि क्षितितल बालनायवेनः उपनीहित कठोरवीर्यः सर्वेभ्यो निजफलम् एव सम्प्रशंसन् भूचक्रे तव यजनात् व्ययं न्यरौषि सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्ये भुवनपतिर्न कश्चनेति त्वद्निन्दावचनपरो मुनीश्वरैस्तैः साभाग्नौ सलपतशाम् अनायिवेनः तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा शिरपरिरक्षिते तदङ्गे त्यक्तागे परिमदितान् अतोरुदण्डात् दोर्दण्डे परिमदिते त्वमाविरासि विख्यातप्रतिरुति तापसोपतिष्ठैः सूदाद्यै परिणुतभाविभूरिवीर्यः वेनात्याः कबलितसम्पतं दरिद्रीम् आक्रान्तं निजतनुषा समामकार्षीः आभूयस्तां निजकुल मुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्तं सुरभितनुम् अतूतुहस्त्वम् आत्मानं यजति मगैस्त्वयि त्रितामन् आरब्धे सततम वाजिमेतयागे स्पर्तालुः शतमकोत्य नीचवेषो कृत्वा स्वं तव तनयान् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवर मण्डले जुगुषौ वृन्दाने कमलभवे कृतो समाप्तौ साक्षात् त्वं मधुरिभु समक्षता स्वयं स्वं तत्तत्तं वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपतः कदापि देव सत्रस्तं मुनिनिवहं हितानि संसन् ऐशिष्टासनकमुखान् मुनीन् प्रसुतान् विज्ञानं सनकमुखोदितं ददान स्वात्मानं स्वयमगमो वनान्तसेवी तत्रादृङ्वपुरीश सत्वरं मे रौगौकं प्रसमवातकेकवासिन् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।